शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीतुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरोऽस्य बीजाय चूडामणि कृतविधुर्वरजी कृतवासुभिः भवो भवतु गव्याजलीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुमिव श्रीगौरवस्य श्रीगौरवास्याम्बुजात् ज्ञात्वा शेषमतं मितेन वदसा सिद्धान्तमुक्तावली गूढार्थान् स्तनुते यथामति महादेवः परेषां कृते। एतावत्पर्यन्तं कुत्रागतं कर्मत्वाद्यनवरुद्धत्वं नाम विशेषणत्वमात्रेण तात्पर्य अविषयत्वे सति विशेषणत्वमात्रेण तात्पर्य अविषयत्वम् इत्येतावत्पर्यन्तम् आगतम्। तस्य अर्थः कः? मुख्यविशेष्यत्वेन तात्पर्य विशेषणत्वमात्रेण तात्पर्य विषयत्व अभावः। विशेषणत्वमात्रेण तात्पर्य विषयत्वं नाम किम् इति चेत् मुख्यविशेष्यत्वेन तात्पर्य अविषयत्वे सति विशेषणत्वेन तात्पर्य विषयत्वम् नाम तत्र केवलं विशेषणत्वेनैव तात्पर्य विषयत्वं स्यात्, मुख्यविशेषत्वेन तात्पर्य विषयत्वं न स्यात् चेत् तद्भवति विशेषणत्वमात्रेण तात्पर्य विषयत्वं तदभावश्च विशेषणत्वमात्रेण तात्पर्य अविषयत्वम्। चैत्रः इव मैत्रो गच्छति चैत्रश्चैत्रं पश्यति, चैत्र एव पचति चैत्रश्चैत्रं पश्यति इत्यत्र चैत्रपदार्थे विशेषणत्वेन मुख्यविशेष्यत्वेन च तात्पर्य विषयत्वमस्ति इत्यतः तत्र विशेषणत्वमात्रेण तात्पर्य विषयत्वं नास्ति। अतः विशेषणत्वमात्रेण तात्पर्य अविषयत्वात् तत्र तत्र सख्यान्वय योग्यत्वम् अस्ति इति आगतमस्ति। यदि च चैत्र इव मैत्रः इत्यादौ चैत्रादेः यदा न विशेषणत्वं तदा चैत्रेऽपि सङ्ख्यान्वयापत्तिः इति एकः दोषः उच्यते। इदानीं चैत्रः इव मैत्रो गच्छति इत्यादौ चैत्रादेः यदा न विशेषणत्वं न तात्पर्यविषयः खलु न विशेषणत्वं चैत्रादेः यदा न विशेषणत्वं कुत्र सादृश्ये इवार्थे सादृश्ये यदा यदि न विशेषणत्वं तत्र तर्हि तत्र किं भवति विशेषणत्वमात्रेण तात्पर्य अविषयत्वम् आगतम् इत्यतः तत्र सङ्ख्यान्वयापत्तिः तदवस्था इति एकः। अपरं किमुच्यते अत्र तात्पर्य अविषयत्वम् इत्येतावत्पर्यन्तं गतं नाम सर्वत्र तात्पर्यं तत्र घटकतया अस्ति। शाब्दबोधे सर्वत्र यथा वा आकाङ्क्षा योग्यता सान्निध्यादि ज्ञानं कारणं तद्वत् तात्पर्य ज्ञानं कारणम् इति नास्ति। यतः तात्पर्यज्ञानस्य कुत्र उपयोगः इत्युक्तौ नानार्थकस्थले एव तात्पर्यस्य उपयोगः। यथा सैन्धवमानय इत्यादि स्थलेषु सैन्धवपदस्य अनेक पदार्थे नाम लवणे अश्वे च शक्तिरस्ति किं कुत्र तत्र तस्य तात्पर्यम् इति चेत् भोजनप्रकरणादौ तस्य लवणे तात्पर्यम् इति तात्पर्यज्ञानं नानार्थकस्थले वा स्थलविशेषे लक्षणादिस्थलेष्वपि नाम इदानीम् अग्रे आगमिष्यति। गङ्गाशब्दस्य किं गङ्गातीरे एव लक्षणा उत शैत्यपावनत्वादि विशिष्टगङ्गातीरे लक्षणा। शैत्यपावनत्वादिकम् अपि तत्र यदि भवति वा भाति न भाति इत्यादिकं यदि वक्तव्यं तर्हि तत्र तात्पर्यं निर्णायकं भवति। तात्पर्यं तथा तादतानुगुण्येन इत्यादिकम् उच्यते। तर्हि किं जागतं शाब्दबोधत्वावच्छिन्नं प्रति नाम यावत् शाब्दबोधं प्रति तात्पर्यज्ञानं हेतुः इति नास्ति। तर्हि यत्र तात्पर्यज्ञानं हेतुरेव न तत्र इदं तात्पर्य अविषयत्वं विषयत्वम् अनेन किं वक्तुं शक्यते। तर्हि चैत्रः पचति इत्यत्रापि तत्र तात्पर्यज्ञानं नापेक्षते। तर्हि विशेषणत्वमात्रेण तात्पर्य अविषयत्वं चैत्र इव मैत्रो गच्छति इत्यत्रापि स्यात्। तात्पर्यज्ञानं तत्र हेतुर्नास्ति इति पक्षे तात्पर्य अविषयत्वं तु अनिष्टपदार्थेपि स्यात्। तर्हि तत्र सङ्ख्यान्वययोग्यत्वं स्यात्। न च शाब्दबोधे तात्पर्यज्ञानस्य हेतुत्वात् नैवमिति वाच्यं। तर्हि किं वदति यदि चैत्रैव मैत्रो गच्छति इत्यादौ चैत्रादेः यदा न विशेषणत्वे तात्पर्यं न विशेषणत्वं नाम न विशेषणत्वे तात्पर्यं तदा तत्र विशेषणत्वमात्रेण तात्पर्य अविषयत्वम् आगतम् इत्यतः
तत्र संख्यान्वयाभिधानयोग्यत्वम् अन्वययोग्यत्वं स्यात् इति चेत् आपाततः शङ्का किमित्युक्तौ न तु शाब्दबोधे तात्पर्यज्ञानस्य हेतुत्वात् नाम शाब्दबोधसामान्ये तात्पर्यज्ञानं हेतुः अतः अत्र एवं वक्तुं न शक्यते यत् चैत्रेव मैत्रो गच्छति इत्यत्र चैत्रपदार्थस्य विशेषणत्वे तात्पर्यं नास्ति इति वक्तुं न शक्यते इति एकदेशिनाम् आशङ्का इति चेत् तस्य समाधानमुच्यते तथा न नानार्थ अतिरिक्तस्थले शाब्दबोधे तात्पर्यज्ञानस्य हेतुत्वे मानाभावात् नानार्थकस्थले एव तात्पर्यज्ञानस्य हेतुत्वम् इदं तु नानार्थकस्थलं नास्ति किं चैत्रेव मैत्रो गच्छति तर्हि तत्र यदा तात्पर्यं नास्ति तदा तु विशेषणत्वमात्रेण तात्पर्याविषयत्वं चैत्रेव मैत्रो गच्छति इत्यत्रापि स्यात् तर्हि चैत्रपदार्थे तु अन्वयापत्तिस्तु तदवस्थ एव इति तर्हि किं तर्हि एतावत्पर्यन्तं यत् तात्पर्यघटितम् उक्तं लक्षणं तत् न युज्यते इति आगतम् इति चेत् उच्यते तदा विशेषणत्वमात्रप्रयोजक प्रथमान्त तत्तत्पद अनुपस्थाप्यत्वं बोध्यम् तर्हि किमागतं विशेषणत्वमात्रप्रयोजकं यत् प्रथमान्तं पदं तत्तदुपस्थाप्यं यत् तद् भिन्नत्वं यत्र पदार्थे तत्र पदार्थे संख्यान्वयः भवति संख्याभिधानयोग्यत्वं वा भवति इति तर्हि किं जायतं चैत्रेव मैत्रो गच्छति इत्यत्र विशेषणत्वमात्र प्रयोजकत्वम् उक्तं कुत्र उक्तं प्रथमान्तपदे उक्तं प्रयोजकत्वं नाम किं कार्यजनन अनुकूलत्वं नाम किं शाब्दबोधे पदज्ञानं कारणम् अतः करणं खलु पदज्ञानं करणं तद्विषयीभूतः शब्दः किं भवति पदं किं भवति प्रयोजकं भवति तर्हि विशेषणत्वमात्रप्रयोजकं यत् प्रथमान्तं पदं चैत्रपदं चैत्रेव मैत्रो गच्छति इत्यत्र चैत्रपदम् यतः चैत्रपदार्थः केवलं विशेषणत्वेनैव तत्र शाब्दबोधे विषयः अतः विशेषणत्वमात्रप्रयोजकं यत् प्रथमान्तपदं चैत्रपदं तत्पद उपस्थाप्यत्वमेव चैत्रपदार्थे अस्ति न तु तद् अनुपस्थाप्यत्वम् मैत्रपदार्थे किमस्ति पदे तादृश पदज्ञानजन्य उपस्थिति विषयत्वं पदार्थोपस्थिति विषयत्वं पदजन्य उपस्थिति नाम पदार्थोपस्थिति उपस्थाप्यं यद्यत् तद्भिन्नत्वं प्रकृते निवेशितम् अनुपस्थाप्यत्वं नाम किं जातम् इदानीं प्रथमान्त विशेषणत्वमात्रप्रयोजक प्रथमान्त पद उपस्थाप्यत्वमेव अस्ति न तु पद तादृशपद अनुपस्थाप्यत्वम् इत्यतः चैत्रेव मैत्रो गच्छति इत्यत्र क्लेशः नास्ति न विशेषणत्वे तात्पर्यं न विशेषणत्वमात्रे तात्पर्यं नाम न विशेषणत्वे तात्पर्यम् इत्यस्य न विशेषणत्वमात्रे कुत्र अस्ति मुक्तावल्यामस्ति पश्यतु यत्र कर्मादौ न विशेषणत्वे तात्पर्यं तद्वारणाय प्रथमान्तेति तर्हि इदानीं प्रथमान्तपदोपस्थाप्यत्वस्य सार्थक्यमुच्यते कुत्र तण्डुलं पचति वा एवं तण्डुलं पचति इत्येव स्यात् तण्डुलं पचति इत्यत्र किमस्ति तत्र विशेषणत्वे प्रथमान्तपदोपस्थाप्यत्वस्य अनुपादाने तर्हि एतावत्पर्यन्तं किमागतं विशेषणत्वमात्रप्रयोजकं यत् प्रथमान्तं पदं तत्तत्पद अनुपस्थाप्यत्वम् इदं तण्डुलपदार्थेऽप्यस्ति इत्यतः तत्र कर्मत्वाद् अनवरुद्धत्वमस्ति न विशेषणत्वे तात्पर्यं न विशेषणत्वमात्रे तात्पर्यं तथा च तण्डुलं पचति इत्यादौ यदि विशेषणत्व मुख्यविशेष्यत्वाभ्यां तण्डुलबोधे तात्पर्यं तत्र तण्डुले संख्यान्वयवारणाय प्रथमान्त इत्यादि इति भावः इदम् आपाततः उच्यते पुस्तकस्य कथमस्ति चैत्रश्चैत्रं पश्यति इतिवत् तण्डुलस्तण्डुलं पचति इत्यभिप्रायः तण्डुलं पचति इति कुत्र इत्युक्तौ काष्ठं पचति तण्डुलं पचति इति प्रयोगाः भवन्ति कथं भवन्ति इत्युक्तौ तत्र कर्तृव्यापारः अतिशयोक्तिः कर्तृव्यापारः तथा न दृश्यते वाचकस्य व्यापारः तथा न दृश्यते एवं भाति यत् तण्डुलः स्वयमेव पचति
काष्ठं पचति इत्यपि प्रयोगः। काष्ठं कथं पचति? काष्ठेन खलु पचति पाचकः इति चेत् तत्र काष्ठं तथा अग्निः तथा अनुकूलः अस्ति यत् केवलम् अग्निः तत्र काष्ठं तत्र स्थापितं तत् तथा शुष्कमस्ति यत् सम्यक् तत्र अग्निरागता तेन न्यूनव्यापारेणैव नाम न्यूनप्रयत्नेनैव तत्र पाकः सम्पन्नः इति वक्तुं किञ्चित् अतिशयेन किं क्रियते कर्मणः करणस्य वा कर्तृत्वेन प्रयोगः अपि दृश्यन्ते प्रामाणिकप्रयोगाः एव दृश्यन्ते इति अभिप्रायः। तण्डुलं पचति इत्यत्र अभिप्रायः कः? कर्मभूतमपि तण्डुलः भूतः अपि तण्डुलः कर्तृवत् व्यवहरति इति प्रयोगः तत्र अभिप्रायः। तर्हि अयं प्रामाणिकप्रयोगः। तादृशस्थले आपाततः उच्यते वस्तुगत्या अत्र तण्डुलं पचति इति द्वितीयान्तं पदमात्रं तत्र उक्त्वा किमुच्यते तण्डुलपदार्थे विशेषणत्वं मुख्यविशेष्यत्वं पाकरूपपदार्थे धात्वर्थे नाम कर्मत्वे पाकनिरूपितकर्मत्व रूपपदार्थे विशेषणत्वेन तात्पर्यविषयत्वमस्ति विशेषणत्वेनापि तद् अभिप्रेतम्। एवं पचति इत्यत्र पाकानुकूलकृतेः अपि तत् आश्रयत्वेन अभिप्रेतं कृतेः आश्रयत्वेन व्यापारस्य इति स्वीकरोतु अभिप्रेतं। तर्हि तत्र विशेषणत्वमात्रेण तात्पर्य अविषयत्वमस्ति विशेषणत्व मुख्यविशेष्यत्वाभ्यां तात्पर्यविषयत्वम् अस्ति तदेव उच्यते। यथा तथा च तण्डुलं पचति इत्यादौ यदि विशेषणत्व मुख्यविशेष्यत्वाभ्यां तण्डुलबोधे तात्पर्यं तत्र तण्डुले संख्यान्वयवारणाय प्रथमान्ते इत्यादि इति भावः। अतः प्रथमान्तपदोपस्थाप्यत्वम् उच्यते। प्रथमान्तपदोपस्थाप्यत्वं तण्डुलम् इत्यत्र नास्ति तण्डुलपदार्थे नास्ति तत्र द्वितीयान्तोपस्थाप्यत्वात् इति तद्वारणाय प्रथमान्तपदोपस्थाप्यत्वं निवेशनीयमिति कर्मत्वाद्यनवरुद्धत्वमात्रोक्तौ विशेषणत्वमात्रेण तात्पर्य अविषयत्वम् इत्येतावन् मात्रोक्तौ तण्डुलं पचति इत्यत्र तण्डुलपदार्थे संख्यान्वयबोधः स्यात् अन्वयापत्तिः इत्यतः प्रथमान्तपदोपस्थाप्यत्वम् इति। किन्तु इदं तथा सम्यक् नास्ति। किमर्थं तण्डुलं पचति इत्यादौ यदा तादृश विशेषणत्व मुख्यविशेष्यत्वाभ्यां यद् तात्पर्यविषयत्वं तर्हि तण्डुलं पचति इत्यत्र तण्डुलगतसंख्यान्वयबोधः इष्यते एव। किमर्थं तण्डुलस्तण्डुलं पचति इति तत्र अभिप्रायः। यथा चैत्रश्चैत्रं पश्यति इत्यत्र कर्मत्वेन कर्तृत्वेनापि तस्य तात्पर्यविषयत्वं तर्हि विशेषणत्व मुख्यविशेष्यत्वाभ्यां तात्पर्यविषयत्वं तर्हि इष्यते तद्गतसंख्याबोधकत्वम् आख्यातेन तद्गतसंख्या उच्यते इति इष्यते। अतः तण्डुलं पचति इत्यत्र क्लेशः नास्ति तद्गतैव संख्या बोध्येत तत्र क्लेशः नास्ति इति चेत् इदमुच्यते। तथा न प्रथमान्तपदोपस्थाप्यत्वं यदि न निवेश्यते चैत्रेण सुप्यते किमुच्यते चैत्रेण सुप्यते इति भावाख्यातस्थले भावाख्यातं नाम किं भावकर्मणः इत्यस्य अभिप्रायः कः? तत्र धात्वर्थापेक्षया आख्यातस्य किमपि अन्यः अर्थः नास्ति। किमर्थं? सुप्यते इति अकर्मकधातुः स्वापधातुः अकर्मकः तर्हि पच्यते तण्डुलः इतिवत् तत्र कर्म बोध्यते इति आख्यातेन वक्तुं न शक्यते। भावाख्यातम् इत्यस्य अभिप्रायः कः? धात्वर्थ एव धात्वर्थ अतिरिक्तार्थः आख्यातस्य नास्ति। तर्हि इदानीं किं जातं? तत्र चैत्रकर्तृकस्वापः इति धात्वर्थमुख्यविशेषकशाब्दबोधो जायते। चैत्रेण सुप्यते इत्यत्र चैत्रकर्तृकस्वापः इत्येव तत्र शाब्दबोधः। तर्हि तत्र किं जातं? विशेषणत्वेन मुख्यविशेष्यत्वेन च यथा चैत्रकर्तृकस्वापः खलु कर्तृत्वं नाम कृतिरूप कर्तृत्व किं कृतिविषयत्वम् अस्ति। चैत्रवृत्ति कृति विषयत्वम् अस्ति स्वापे। तर्हि कृतौ विशेषणतया तत् भाति मुख्यविशेष्यतया च भाति। तर्हि किं जातं? विशेषणत्वमात्रेण तात्पर्य अविषयत्वं तत्र आगतं। किमर्थं? विशेषणत्व मुख्यविशेष्यत्वाभ्यां तात्पर्यविषयत्वात्। तर्हि किं जातं? तर्हि तत्र संख्यान्वय योग्यतापत्तिः। तर्हि इदमुपक्षं तर्हि तदेव उच्यते धात्वर्थस्य स्वापस्य विशेषणत्वेन तात्पर्यविषयत्वसम्भवात् तत्र आख्यातार्थसंख्यान्वय वारणाय वस्तुगत्या चैत्रेण सुप्यते इत्यत्र आख्यातेन किं गता संख्या उच्यते? चैत्रगता संख्या उच्यते इति वक्तव्यम्।
अतः तत्र स्वापगतसङ्ख्यान्वयापत्तिवारणाय किमुच्यते तत्र प्रथमान्तपदोपस्थाप्यत्वं तत्र नास्ति इति कृत्वा न तत्र संख्यान्वययोग्यत्वापत्तिः अथवा तद्विशेष्यकसंख्याप्रकारकशाब्दबोधापत्तिः इत्यतः प्रथमान्तपदोपस्थाप्यत्वम् इति। इदानीम् एतावत्पर्यन्तं विशेषणत्वमात्रेण तात्पर्याविषयत्वे सति प्रथमान्तपदोपस्थाप्यत्वम् इति वा विशेषणत्वमात्रप्रयोजक प्रथमान्तपद अनुपस्थाप्यत्वे सति प्रथमान्तपदोपस्थाप्यत्वं वा इति इदं कर्मत्वाद्यनवरुद्धत्वे सति प्रथमान्तपदोपस्थाप्यत्वम् इत्यस्य अर्थवर्णनं कृतं दलसार्थक्यादिनं च कृतम्। इदानीं द्वितीयदलस्य प्रकारान्तरेण प्रयोजनं वक्तुम् अन्यथा प्रथमदलार्थमाह। इदानीम् एतावत्पर्यन्तं प्रथमदलार्थः द्वेधा सम्पन्नः तात्पर्यघटितः तात्पर्य अघटितश्चेत् द्वेधा सम्पन्नः। किं विशेषणत्वमात्रेण तात्पर्याविषयत्वं विशेषणत्वमात्रप्रयोजक प्रथमान्तपद अनुपस्थाप्यत्वम्। इदानीम् अन्यथा प्रथमान्त नाम कर्मत्वाद्यनवरुद्धत्वम् इत्यस्य किं तत्र मूले किमस्ति इदानीं यद्वा धात्वर्थ अतिरिक्ताविशेषणत्वं प्रथमदलार्थः। कर्मत्वाद्यनवरुद्धत्वम् इत्यस्य अर्थः कः? धात्वर्थ अतिरिक्त अविशेषणत्वं। धात्वर्थातिरिक्तपदार्थे विशेषणतया तात्पर्य अविषयत्वम् इत्यर्थः इति कर्मत्वाद्यनवरुद्धत्वम् इत्यस्य अर्थः। किमर्थम् एवं स्वीक्रियते? तेन चैत्र इव मैत्रो गच्छति इत्यादौ चैत्रादेर्वारणम्। चैत्र इव मैत्रो गच्छति इत्यत्र चैत्रपदार्थे चैत्रपदार्थः कथमस्ति? धात्वर्थः गमनं। चैत्र इव मैत्रो गच्छति इत्यत्र धात्वर्थः गमनं। धात्वर्थ अतिरिक्ते सादृश्ये विशेषणतया तदन्वेति। धात्वर्थ अतिरिक्त विशेषणत्वमेव अस्ति, धात्वर्थ अतिरिक्त अविशेषणत्वं नास्ति इति तत्र वारणाय कर्मत्वाद्यनवरुद्धत्वम् इत्यस्य धात्वर्थातिरिक्त अविशेषणत्वम् इत्यर्थः स्वीक्रियते। इदानीं यदि इदानीं प्रथमान्तपदोपस्थाप्यत्वं यदि न निवेश्यते तदा स्तोकं पचति इत्यादौ स्तोकादेर्वारणाय द्वितीयदलस्य द्वितीयदलं तस्य द्वितीयान्तपदोपस्थाप्यत्वात् वारणमिति। स्तोकं पचति मृदु पचति इत्यादि स्थलेषु स्तोकपदार्थः कः इत्युक्तौ क्रियाविशेषणं। क्रियाविशेषणानां कर्मत्वं क्लीबता चेत् तत्र द्वितीया विभक्तिः नपुंसकत्वं च आगच्छति। तर्हि तत्र वस्तुगत्या तत्र कथं शाब्दबोधः भवति? स्तोकाभिन्नः पाकः अथवा स्तोकाभिन्नपाकानुकूलकृत्याश्रयश्चैत्रः स्तोकं पतति चैत्रः इति यदि स्वीक्रियते तर्हि अत्र किं जातं? यदि धात्वर्थातिरिक्त अविशेषणत्वं कर्मत्वाद्यनवरुद्धत्वम् इति स्वीक्रियते प्रथमान्तपदोपस्थाप्यत्वं च न स्यात्। तर्हि किं जातं? स्तोकं पचति इत्यत्र स्तोकपदार्थः कुत्र विशेषणतया अस्ति? धात्वर्थे, न तु धात्वर्थातिरिक्ते। तर्हि धात्वर्थातिरिक्त अविशेषणत्वं स्तोकपदार्थे अस्ति इति कृत्वा तस्य संख्यान्वययोग्यत्वं स्यात्, संख्याभिधानयोग्यत्वं वा स्यात् स्तोकपदार्थस्य। तद्वारणाय प्रथमान्तपदोपस्थाप्यत्वं। तत्र तु द्वितीयान्तपदोपस्थाप्यत्वमस्ति कर्मत्वात् क्रियाविशेषणानाम् इति नियमेन तदेव उच्यते इति द्वितीयदलं। तस्य द्वितीयान्तपदोपस्थाप्यत्वात् कस्य? स्तोकपदार्थस्य द्वितीयान्तपदोपस्थाप्यत्वात् वारणमिति। अतः किमस्ति? प्रथमान्तपदोपस्थाप्यत्वाभावादित्यर्थः द्वितीयान्तपदोपस्थाप्यत्वादित्यस्य। अत्र कल्पे चैत्र एव पचति इत्यादौ चैत्रे संख्यान्वयोपपादनं सुधीभिर्विभावनीयम्। नाम चैत्र एव पचति इत्यत्र इदानीं धात्वर्थातिरिक्ताविशेषणत्वे सति प्रथमान्तपदोपस्थाप्यत्वं। तर्हि अत्र चैत्र एव पचति इत्यत्र एव पदार्थैकदेशे अन्योन्याभावे चैत्रपदार्थस्य प्रतियोगितयान्वयः। अतः तत्र किं धात्वर्थातिरिक्ताविशेषणत्वमात्रेण तात्पर्य अविषयत्वमेव तर्हि सुधीभिर्विभावनीयम् इत्यस्य अभिप्रायः कः इत्युक्तौ पूर्वमपि एवमेव आगतं खलु। विशेषणत्वेन तात्पर्य अविषयत्वम् इति यद्युच्यते तर्हि चैत्र एव पचति इत्यत्र विशेषणत्वेन तात्पर्य विषयत्वम् अस्ति इति दोषः उक्तः। तर्हि तत्र वारणाय किं कृतं? मात्रपदार्थः निवेशितः, मात्रपदं निवेशितं। विशेषणत्वमात्रेण तात्पर्य अविषयत्वम् इति। तर्हि तत्र विशेषणत्वं मुख्यविशेष्यत्वाभ्यां तात्पर्यविषयत्वात् विशेषणत्वमात्रेण तात्पर्याविषयत्वम् इति यथा आनीतं तद्वत् प्रकृतेपि
धात्वर्थातिरिक्त मात्रेण तात्पर्याविषयत्वं। तर्हि अत्र किं जातं धात्वर्थातिरिक्त किं धात्वर्थ अतिरिक्त विशेषणत्व मात्रेण क्षम्यतां धात्वर्थातिरिक्त विशेषणत्व मात्रेण तत्र विशेषणत्व मात्रेण इत्यागतम् अत्र धात्वर्थातिरिक्तत्वं नूतनं योज्यते धात्वर्थातिरिक्त विशेषणत्व मात्रेण तात्पर्याविषयत्वं। तर्हि किं जातम् अत्र विशेषणत्व मुख्य विशेष्यत्वाभ्यां तात्पर्यविषयत्वात् धात्वर्थातिरिक्त पदार्थे विशेषणत्व मात्रेण तात्पर्यविषयत्वं नास्ति। धात्वर्थातिरिक्त तत्र किमासीत् कर्मत्वादी इति अविवक्षितं कर्मत्वादीत्यस्य इतरपदार्थत्वात् इतरपदार्थविशेषणत्वेन तात्पर्याविषयत्वम् इत्युक्त्वा इतरत्वित्यपि व्यर्थं तस्यापि सार्थक्यं नास्ति इति कृत्वा विशेषणत्वेन तात्पर्याविषयत्वम् इति पर्यवसितं। तदुत्तरम् एवकारार्थस्थले पुनः क्लेशः भवति इति कृत्वा विशेषणत्वं मात्रेण इत्युक्तम्। इदानीं प्रकृतेपि तत्र अन्यत् नाम किम् इत्युक्तौ कर्मत् अन्यत् इत्युक्तम्। इदानीं प्रकृते सः कः धात्वर्थ अतिरिक्तः धात्वर्थ अतिरिक्त पदार्थे धात्वर्थ चैत्र एव पचति इत्यत्र धात्वर्थ अतिरिक्त पदार्थे विशेषणत्व मात्रेण तात्पर्याविषयत्वम् इति इदानीं स्वीक्रियते। इदानीं धात्वर्थातिरिक्तः पदार्थः एवकारार्थघटकीभूत भेदः तत्र चैत्रपदार्थः विशेषणत्व मात्रेण तात्पर्यविषयः न विशेषणत्वेनापि तात्पर्यविषयः मुख्यविशेषत्वेनापि तात्पर्यविषयः इति कृत्वा अत्र अन्तितो कृत्वा धात्वर्थातिरिक्त विशेषणत्व मात्रेण तात्पर्याविषयत्वम् इति अर्थः वक्तव्यः इति अभिप्रायः। इदानीं अतिरिक्त विशेषणत्व मात्रेण तत्र तत्र नाम तन्निष्ठ विशेष्यता निरूपित विशेषणत्व मात्रेण तात्पर्य विषयत्वं नास्ति। इदं जातं। तर्हि एतावता किं तर्हि एतावता किं जागतम् इत्युक्तौ संख्यान्वयबोधं प्रति नाम आख्यातार्थ संख्यान्वयबोध अन्वयबोधो नाम शाब्दबोधः संख्याविषयकशाब्दबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं कारणम् नाम यद्धर्मिक संख्याप्रकारकशाब्दबोधः अपेक्षते तस्मिन् पदार्थे प्रथमान्तपदोपस्थाप्यत्वम् अपेक्षते इत्यागतम्। इदानीं किं वदन्ति इत्युक्तौ अत्र प्रथमान्तपदोपस्थाप्यत्वं संख्यान्वयबोधं प्रति कारणम् इति कार्यकारणभावः आगतः। इदं स्वातन्त्र्येण न कारणं संख्यान्वयबोधं प्रति न स्वातन्त्र्येण प्रथमान्तपदोपस्थाप्यत्वं हेतुः। किमर्थम् आख्यातेन भावना अनवगाहि संख्यान्वयबोधस्य कुत्राप्यजननात् इति। भावना नाम किम् इत्युक्तौ मुख्यं भाक्तं कर्तृत्वं मुख्यं कर्तृत्वं नाम कृत्याश्रयत्वं भाक्तं नाम लाक्षणिकम् अग्रे उच्यते रथो गच्छति चैत्रः जानाति इत्यादिषु नाम आख्यातार्थः। इदानीं पूर्वम् उक्तं खलु आख्यातस्य कृतिः संख्या इति अर्थद्वयं भवति। कदापि एवं न भवति यत् आख्यातस्य यः भावना नाम किम् इत्युक्तौ कृतिर्वा भवतु अन्यः कश्चित् लाक्षणिकपदार्थो वा भवतु शक्यस्तु कृतिः शक्यः पदार्थः लाक्षणिकपदार्थाः भवन्ति व्यापारः आश्रयत्वं प्रतियोगित्वं न सा भावना प्रकृतेन अभिप्रेता अतः एव उच्यते तत्र भावना इत्यस्य आख्यातार्थः इत्यर्थः। प्रकृते अस्माकं कथं स्वीकर्तव्यम् इत्युक्तौ कृतिः इति वा स्वीकर्तव्यं तदतिरिक्तं लक्षणया नाम कृतिः शक्यः भवति लक्षणया चेत् तत्र किं भवति व्यापारः वा रथो गच्छति इत्यत्र अस्ति
व्यापारः वा भवेत् यतः रथ गमनानुकूलकृत्य आश्रयत्वं रथेन सम्भवति अग्रे आगमिष्यति व्यापारः इति वा वक्तव्यम् आख्यातस्य अर्थः आश्रयत्वम् इति वा वक्तव्यम् एवं घटः नश्यति प्रतियोगी घटः इति तत्र प्रतियोगित्वम् अर्थः इत्येवं रूपेण तत्र इदं सर्वं भाक्तं कर्तृत्वम् इयं भावना मुख्यभाक्त साधारणं कर्तृत्वं भावना इति स्वीक्रियते तर्हि आख्यातेन भावना अनवगाहि संख्यान्वयबोधस्य कुत्राप्य जननात् नाम भावना अविषयकः संख्या मात्र विषयकः शाब्दबोधः कुत्रापि न जायते अतः पृथक् संख्यान्वयबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं हेतुः इति वक्तुं न समीचीनम् संख्यान्वयबोधत्व व्यापक भावनान्वयबोधत्व आवच्छिन्न हेतुभूत तादृश प्रथमान्तपदोपस्थाप्यत्व रूप कारण विरहेणैव प्रथमान्तपद अनुपस्थाप्ये संख्यान्वय आपत्य संभवात् नाम किमुच्यते अत्र पार्थक्येन न भवति इदानीं कार्यकारणभावयोः इदानीं कार्यतावच्छेदकं संख्यान्वयबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं यदि हेतुः उच्यते तर्हि कार्यं किं संख्यान्वयबोधः कार्यतावच्छेदकं संख्यान्वयबोधत्वम् एतादृश संख्यान्वयबोधत्वापेक्षया भावनान्वयबोधत्वं व्यापकः धर्मः तर्हि भावनान्वयबोधः कुत्रापि प्रथमान्तपद अनुपस्थाप्ये पदार्थे नाम इदानीं कथमस्ति संख्यान्वयबोधत्व व्यापकं यत् भावनान्वयबोधत्वं संख्यान्वयबोधत्व व्यापकं यत् भावनान्वयबोधत्वं तदवच्छिन्न हेतुभूत नाम तदवच्छिन्न कार्यतानिरूपित कारणता नाम तादृश शाब्दबोधत्वावच्छिन्न भावनान्वय अवगाहि शाब्दबोधत्वावच्छिन्न कार्यतानिरूपित कारणता आश्रयः किं प्रथमान्तपदोपस्थाप्यत्वं रूप कारण विरहेणैव प्रथमान्तपद अनुपस्थाप्ये संख्यान्वयापत्तिः न संभवति नाम इदानीं भावना विषयक शाब्दबोधे अपि प्रथमान्तपदोपस्थाप्यत्वं हेतुः अपेक्षते इदानीं व्यापक कार्यं प्रति यत् कारणं तद्विरहादेव व्याप्य कार्यं न उत्पद्यते इति वक्तुं शक्यते व्याप्य धर्मावच्छिन्न कार्यं न उत्पद्यते संख्यान्वयबोधो कुतो न जायते एतावत्पर्यन्तं किं जातं कारणं प्रथमान्तपदोपस्थाप्यत्वं चेत् प्रथमान्तपद अनुपस्थाप्ये पदार्थे संख्यान्वयबोधो न भवति किमर्थं प्रथमान्तपदोपस्थाप्यत्वरूप कारणस्य अभावात् इति वक्तव्यम् तदपेक्षया इदं प्रथमान्तपदोपस्थाप्यत्वं संख्यान्वयबोधत्वस्य यद् व्यापकीभूतः धर्मः भावनान्वयबोधत्वं तदवच्छिन्नं प्रत्यपि इदं हेतुः यत्र इदं कारणं नास्ति तत्र भावनान्वय विषयक शाब्दबोध एव न जायते इति उपपाद्यते चेत् तेन अर्थतः किं सिद्धं संख्यान्वयबोधोऽपि न जायते इत्येव सिद्धं तर्हि पृथक् संख्यान्वयबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं हेतुः इति वक्तव्यस्य अपेक्षा नास्ति आपत्तिसम्भवात् न च निरुक्त प्रथमान्तपदोपस्थाप्यत्वस्य जन्यतावच्छेदकं भावनान्वयबोधत्वं वेत्यत्र विनिगमनाविरहः तथा नास्ति अवश्यं तत्र पृथक् कार्यकारणभावः वक्तव्यः यत् संख्यान्वयबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं हेतुः अथवा भावनान्वयबोधं प्रति प्रथमान्तपदोपस्थाप्यत्वं हेतुः इत्यत्र विनिगमकं किमपि नास्ति न व्यापक धर्मावच्छिन्नं प्रत्येव अस्य कारणत्वं न तु व्याप्य धर्मावच्छिन्नं प्रति इत्यत्र किमपि विनिगमनं नास्ति इत्यतः अवश्यं पृथक् कार्यकारणभावः अङ्गीकर्तव्यः भावनान्वयबोधं प्रत्यपि प्रथमान्तपदोपस्थाप्यत्वं हेतुः स्यात् संख्यान्वयबोधं प्रत्यपि प्रथमान्तपदोपस्थाप्यत्वं हेतुः स्यात् इति वक्तव्यमेव इति चेत् तथा नास्ति नाम संख्या अविषयक भावना मात्र विषयक शाब्दबोधः अपि क्वचित् सम्भवति प्रथमान्तपदोपस्थाप्यत्वे सति अनेन किं जातम् अस्य व्याप्यत्वं निश्चीयते संख्यान्वयबोधस्य कुत्र इति चेत् दाराः सन्ति इति प्रयोगः
दाराशब्दः दाराशब्दः नित्यबहुवचनान्तः तर्हि तत्र दाराः सन्ति इत्यत्र अन्वयबोधः कथं भवति इत्युक्तौ भवनाश्रयः पत्नी दाराशब्दस्य अर्थः कः पत्नी पत्नी भवनाश्रयः इति तत्र शाब्दबोधः तत्र किं संख्यान्वयबोधो भवति वा आख्यातेन बहुत्वसंख्या वक्तव्या तदुच्यते वा न किमर्थं तत् नित्यबहुवचनान्तं तत्र बहुत्वं न विवक्षितम् इदानीं रामस्य दाराः सन्ति इति प्रयोगः दाराशब्दप्रयोगे रामस्य दाराः सन्ति तावता रामस्य बहुपत्नीकत्वं तत्र न उपपाद्यते रामस्य एका एव पत्नी सीता तथापि दाराः सन्ति इत्येव प्रयोगः शब्दस्य तथा यथा अपशब्दः अस्ति नित्यबहुवचनान्तः आपः अपः अद्भिः अद्भ्यः अद्भ्यः अपाम् अप्सु इति तत्र एकवचनान्तप्रयोगः नैव शक्यते तद्वत् प्रकटयति तर्हि इदानीम् अत्र तदेव उच्यते विनिगमनाविरहः इति चेत् तत्र उच्यते संख्यान्वयम् अविषयीकृत्यापि भावनान्वयबोधस्य अनुभवसिद्धतया तत्र आख्यातार्थ भावना नाम का कर्तृत्वं खलु सन्ति इत्यत्र नाम यत्र असधातुः आगच्छति तत्र अकर्मकत्वात् तत्र भवन आश्रयः इत्येव आगच्छति कृतिः किमपि नास्ति तत्र तदनुकूला कृतिः इत्यादिकं न भवति तिष्ठति इत्यादि स्थलेषु अपि भवनानुकूला कृतिः इति न सम्भवति भवनम् अस्ति तावदेव भवन आश्रयत्वम् इत्येव तर्हि तत्र आख्यातस्य आश्रयत्वं तदेव प्रकृते भावना संख्यान्वय अविषयक भावनान्वय विषयक बोधः अन्वय विषयकः न संख्या विषयक संख्या अविषयक भावना विषयक बोधः तत्र अस्ति दाराः सन्ति इत्यत्र अस्ति तर्हि इदानीं किं जातं विनिगमनाविरहः इति नास्ति संख्यान्वयबोधत्वावच्छिन्नं प्रति इत्येव वक्तव्यम् इति किमपि नास्ति भावनान्वयबोधः तत्र व्यापकः इति अनेन सिद्ध्यति संख्यान्वयम् अविषयीकृत्य भावनान्वयबोधस्य अनुभवसिद्धतया भावनान्वयबोधत्वस्य जन्यतावच्छेदकत्व अवच्छेदकत्वेन संख्यान्वयबोधत्वस्य तथात्वे मानाभावात् तदेव उच्यते संख्यान्वयबोधत्वस्य तथात्वे नाम जन्यतावच्छेदकत्वे प्रमाणं नास्ति नाम क्वचित् संख्या मात्रं विषयः भवति भावना विषयः न भवति नाम व्याप्यव्यापकभावः उच्यते कुत्रचित् स्थलविशेषे भावनान्वयबोधत्वं जन्यतावच्छेदक तत्र कथमस्ति पाठः संख्यान्वयम् अविषयीकृत्यापि भावनान्वयबोधस्य जन्यतावच्छेदकत्व आवश्यकत्वेन अत्र अत्र पाठः सम्यक् नास्ति जन्यतावच्छेदकत्वस्य आवश्यकत्वेन वा संख्यान्वयबोधत्वस्य तथात्वे मानाभावात् तर्हि एतादृशस्थले जन्यतावच्छेदकं किं भावनान्वयबोधत्वं वा संख्यान्वयबोधत्वं वा दाराः सन्ति इत्यत्र भावनान्वयबोधत्वमेव भवति तर्हि किं जातम् अवश्यं तत्र प्रथमान्तपदोपस्थाप्यत्वनिरूपित जन्यतावच्छेदकं भावनान्वयबोधत्वं भवेत् संख्यान्वयबोधत्वं भवेत् इत्यत्र नियमः नास्ति अतः पृथगत्र संख्यान्वयबोधत्वं प्रति बोधत्वावच्छिन्नं प्रति प्रथमान्तपदोपस्थाप्यत्वं कारणम् इति वक्तव्यस्य अपेक्षा नास्ति इति अभिप्रायः भावनान्वयबोधत्वावच्छिन्नं प्रति नाम कार्यकारण विचारः अन्यः कार्यकारणभावस्य उपस्थापनम् अन्यत् इदं प्रथमान्तपदोपस्थाप्यत्वादिकम् अपेक्षते इति एकं किन्तु कार्यतावच्छेदकं किं भावनान्वयबोधत्वं वा संख्यान्वयबोधत्वं वा इत्युक्तौ भावनान्वयबोधत्वमेव इत्यभिप्रायः मानाभावात् जातम् इदानीं गौरवात् किमुच्यते कुत्र एवं व्यापारेपि न शक्तिः गौरवात् इदानीं तर्हि कृतौ एव शक्तिः इत्यागतम् एतावता कुत्र आरब्धम् इत्युक्तौ कर्तरिशक्तिः न तु कृतौ इति व्याकरणमतं
असति बाधके त्यज्यते इत्यत्र बाधकसत्वात् गौरवात् त्यज्यते अतः कृतावेव शक्ति स्वीक्रियते न तु कर्तरी इत्यादिकम् आगतम् अत एव गौरवादेव व्यापारेऽपि न शक्तिः व्यापारे शक्तिः इति एवम् एवं तर्हि लकारसामान्यस्य व्यापारः अर्थः इति मीमांसकमतं दूषयति गौरवात् इति किमर्थं व्यापारत्वं नाम किं तज्जन्यत्वे तज्जन्यजनकत्वं तर्हि जन्यत्वघटितत्वात् कृतित्वापेक्षया व्यापारत्वं यदस्ति यथा वा कर्तृत्वं नाम किं कृत्याश्रयत्वं तदपेक्षया कृतित्वं किं लघुभूतम् इति लाघवात् कृतौ विशक्तिः इति यथा तद्वत् प्रकृतेऽपि व्यापारत्वं नाम किं तज्जन्यत्वे तज्जन्यजनकत्वं तदपेक्षया कृतित्वमेव लघुभूतम् इत्यतः व्यापारेऽपि न शक्तिः नन् वाक्यातस्य न यत्नार्थकत्वं रथो गच्छति इत्यादौ तदभावेन आख्यातपदप्रयोगात् आख्यातपद अप्रयोगात् वा आख्यातस्य न यथार्थकत्वं रथो गच्छति तदभावेपि आख्यातपदप्रयोगात् आख्यातपदप्रयोगात् तर्हि आख्यातेन रथो गच्छति इत्यत्र तु उपयुज्यते तत्र कृत्याश्रयत्वं तु वक्तुं न शक्यते रथे अचेतने तर्हि तत् कथम् इति चेत् तत्र उच्यते रथो गच्छति इत्यत्र गमनानुकूलव्यापारस्य न बोधः किन्तु गमनाश्रयत्वस्यैवेति नवीनमतमाः आश्रयतः भवतु व्यापारे आश्रयत्वे वा लक्षणा इति उक्तम् आदौ नाम व्यापारे वा लक्षणा कुत्र व्यापारे लक्षणा रथो गच्छति इत्यत्र आख्यातस्य व्यापारे लक्षणा व्यापारापेक्षया तत्र व्यापारः इति किम् अधिकम् अस्ति धातुना एव व्यापारः उच्यते खलु गच्छति इत्यत्र गमनमेव व्यापारः तदपेक्षया अन्यः व्यापारः किं गमनानुकूलव्यापारः किं भवति गमनमेव व्यापारः इति चेत् तर्हि आश्रयत्वे वा लक्षणम् उक्तं ननु वाक्यातस्य किं रथो गच्छति इत्यत्र गमनानुकूलव्यापारस्य न बोधः किन्तु गमनाश्रयत्वस्यैवेति नवीनमतमाः नवीनायः उच्यते गमनाश्रयत्वे तर्हि आश्रयत्वे लक्षणा लक्षणा निरूढक्षणा न तु शक्यसम्बन्धरूपा क्वचित् तथैव पाठः क्वचित् तथैव आश्रयत्वे एव लक्षणा इति पाठः जानाति इत्यादौ आश्रयत्वे जानाति जानाति इत्यादौ आश्रयत्वे किमर्थं ज्ञानानुकूलकृतिः इति किमपि न भवति ज्ञानाश्रयत्वम् इति अत्र किमुच्यते चक्षुर्जानाति इत्यादौ व्यापारो जनकत्वे वा लक्षणा स्वीकारात् जानाति इत्यादौ आख्यातस्य आश्रयत्वे लक्षणा नियमः न सम्भवति इत्यतः आदाविति जानाति इत्यादौ सर्वत्र तदेव उच्यते न तु जानाति इति यत्र यत्र प्रयुज्यते तत्र सर्वत्रापि आश्रयत्वे लक्षणा इति न किमर्थं चैत्रः जानाति इत्यत्र सम्भवति चक्षुर्जानाति इत्यत्र न सम्भवति अतः व्यापारे वा चक्षुर्व्यापारः व्यापारे वा नाम ज्ञानानुकूलव्यापाराश्रयः चैत्रः चक्षुः इति भवेत् तत्र अथवा ज्ञानजनकत्वं ज्ञानजनकश्चक्षुः ज्ञानजनकं चक्षुः जनकत्वे वा व्यापारे वा नाम तत्र द्रष्टव्यं समभिव्याहृतं किं पदमस्ति तस्य अर्थः कः तर्हि तदन्वययोग्यपदार्थे लक्षणा स्वीक्रियते इत्यभिप्रायः चैत्रः जानाति इत्यत्र आश्रयत्वे चक्षुर्जानाति इत्यत्र व्यापारे वा जनकत्वे वा लक्षणा न सम्भवति इत्यतः आहा आदिना इति आदिना इच्छति यतते इत्यादि संग्रहः नश्यति इत्यादौ इत्युक्तं खलु नश्यति इत्यत्र प्रतियोगित्वे निरूढलक्षणा निरूढलक्षणा क्वचित् तथैव आदिना इच्छति इत्यादौ इदमत्र बोध्यं तण्डुलं पचति चैत्रः इत्यादौ कर्मत्वं द्वितीयार्थः तण्डुलस्य आधेयतया अन्वयः कर्मत्वस्य पाके पाकस्य आख्यातार्थकृतौ तस्याश्चैत्रे इति तण्डुलकर्मक पाकानुकूलकृतिमांश्चैत्र इति बोधः तण्डुलं पचति चैत्र सर्वदा न्याये यदा शाब्दबोधप्रक्रिया उच्यते अन्ते प्रथमान्तं पदं स्यात् तण्डुलं पचति चैत्रः तण्डुलपदस्य प्रकृतेः तण्डुलमर्थः द्वितीयायाः कर्मत्वं प्रकृत्यर्थस्य प्रत्ययार्थे आधेयतासम्बन्धेन तर्हि चैत्रनिष्ठं कर्मत्वं कर्मत्वस्य निरूपकतासम्बन्धेन पाके अन्वयः
पाकस्य अनुकूलतासम्बन्धेन कृतौ अन्वयः आख्यातार्थकृतौ आख्यातार्थकृतेः आश्रयतासम्बन्धेन चैत्रे अन्वयः तर्हि पाकनिष्ठकर्मतानिरूपक तण्डुलनिष्ठ कर्मतानिरूपक पाकानुकूल कृत्याश्रयः चैत्रः चैत्रेण पच्यते तण्डुलः इत्यत्र कृतिः तृतीयार्थः कृतिः चैत्रपदार्थस्य कृतौ आधेयतासम्बन्धेन चैत्रवृत्तिः कृतिः कृतिजन्यः पाकः खलु आधेयतया चैत्रादेयरन्वयः तस्याश्च धात्वर्थे पाके आत्मने तस्य आत्मने पदार्थफले तस्य आश्रयतासम्बन्धेन तण्डुले नाम किमस्ति फलं व्यापारश्चेति धात्वर्थः इति अस्ति फलावच्छिन्नव्यापारो वा विक्लिप्तिः तस्य फलं पाकेन किं जायते विक्लिप्तिः नाम किं कुक्ड तत्र पक्वं यदा भवति तदा किं भवति उच्छूनता पक्वं भवति खलु तत् अन्नं सा विक्लिप्तिः फलं पाकस्य व्यापारः विक्लिप्त्यनुकूलव्यापारः पाकः इति यदा कर्मणि प्रयोगः क्रियते कर्तरि प्रयोगे तु विक्लिप्ति विशिष्टः व्यापारः बोध्यते कर्मणि स्थले तु व्यापारजन्य विक्लिप्तिः विशेषविशेषणभावे व्यत्यासो भवति तर्हि किं भवति चैत्रेण पच्यते तण्डुलः चैत्रपदार्थस्य कृतौ वृत्तित्वसम्बन्धेन आधेयतासम्बन्धेन अन्वयः कृतेश्च जन्यतासम्बन्धेन विक्लिप्तौ व्यापारे अन्वयः व्यापारस्य जन्यतासम्बन्धेन विक्लिप्तौ अन्वयः इदं द्वयमपि व्यापारः विक्लिप्तिश्चेति नाम फलमित्युच्यते तत् फलं व्यापारश्च विक्लिप्तेश्च आश्रयतासम्बन्धेन आश्रयता विक्लिप्तिः अस्ति आख्यातस्य कः अर्थः कर्मत्वं नाम प्रकृते आश्रयत्वे अन्वयः आश्रयत्वस्य तण्डुले अन्वयः तर्हि चैत्रवृत्ति कृतिजन्य व्यापारजन्य विक्लिप्त्याश्रयः तण्डुलः तदेव उच्यते चैत्रवृत्ति कृतिजन्य पाकजन्य फलाश्रयस्तण्डुलः फलं नाम किं विक्लिप्ति इत्यन्वयबोधः कृतां नाम कृत्प्रत्ययस्थले तु कर्ता कर्म च अर्थः नाम चैत्रः पक्ता तण्डुलः पक्वः इत्यस्ति पक्ता इत्यस्ति पक्ता इत्यत्र प्रकृतेः पाकः अर्थः क्तप् इति किं कृत्प्रत्ययः क्तप्रत्ययस्य कर्ता अर्थः कर्ता इत्येव अर्थः तर्हि पाकानुकूलकृत्याश्रय अभिन्नः चैत्रः पाकजन्य फलाश्रय अभिन्नः तण्डुलः पक्वः तण्डुलः इत्यत्र इत्यादौ अभेदान्वयानुरोधात् नामार्थयोः भेदान्वयबोधस्य अव्युत्पन्नत्वादित्यन्यत्र विस्तरः नाम तत्र कथम् अन्वेति इत्यादिकं भवति साक्षात् कथम् अन्वयः भेदसम्बन्धेन तद् अत्र नापेक्षते एतावता अलं तर्हि अन्ततो गत्वा सतिबाधिके त्यज्यते इत्यत्र बहुत्र त्यज्यते इत्येव अन्वयबोधस्थले बहुत्र व्याकरणमतेन सह मीमांसकमतेन सह अपि विरोधः अत्र स्वाभाविकः अग्रे उपमानात् शक्तिग्रहः इति तदग्रे